प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति इति श्रीशिवद्वादशनामस्तोत्रं सम्पूर्णम्। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति इति श्रीशिवद्वादशनामस्तोत्रं सम्पूर्णम्।